श्रीवरलक्ष्मी देवतायै पुष्पैः पूजयामि। ओं वरलक्ष्म्यै नमः। ओं वसुप्रदायै नमः। ओं शुभायै नमः। ओं हिरण्यप्राकारायै नमः। ओं समुद्रतनयायै नमः। ओं जयायै नमः। ओं मंगलादेव्यै नमः। ओं विष्णुवक्षस्थलस्थितायै नमः। ओं प्रसन्नाक्ष्यै नमः। ओं नारायणसीमाश्रितायै नमः। ओं दारिद्र्यध्वंसिन्यै नमः। ओं सर्वोपद्रववारिण्यै नमः। ओं नवदुर्गायै नमः। ओं महाकाल्यै नमः। ओं ब्रह्मविष्णुशिवात्मिकायै नमः। ओं त्रिकालज्ञानसम्पन्नायै नमः। ओं भुवनेश्वर्यै नमः। दशाब्दं गुग्गुलुपेतं सुगन्धं च मनोहरं धूपं दास्यामि देवेसि वरलक्ष्मी गृहाणतम्। श्रीवरलक्ष्मी देवतायै धूपमाघ्रापयामि। गुरुताक्तवर्तिसंयुक्तमन्दा दीपं दास्यामि ते देवी गृहाणमुदिता भव। श्रीवरलक्ष्मी देवतायै दीपं समर्पयामि। नैवेद्यं षड्रसोपेतं दधिमध्वाज्यसंयुतं नानाभक्ष्यफलोपेतं गृहाण हरिवल्लभे। श्रीवरलक्ष्मी देवतायै धूपदीपानन्तरम् आचमनीयं समर्पयामि। श्रीवरलक्ष्मी देवतायै नैवेद्यं समर्पयामि। घनसारसुगन्धेन मिश्रितं पुष्पसितं पानीयं गृह्यतां देवी शीतलं सुमनोहरम्। श्रीवरलक्ष्मी देवतायै पानीयं समर्पयामि। पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवरलक्ष्मी देवतायै ताम्बूलं समर्पयामि। नीराजनं समानितं कर्पूरेण समन्वितं तुभ्यं दास्याम्यहं देवी गृह्यतां विष्णुवल्लभे। श्रीवरलक्ष्मी देवतायै नमः। नीराजनं समर्पयामि। पद्मासने पद्मकरे सर्वलोकैकपूजिते नारायणप्रिये देवी सुप्रीता भव सर्वदा। श्रीवरलक्ष्मी देवतायै नमः। मन्त्रपुष्पं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। श्रीवरलक्ष्मी देवतायै नमः। प्रदक्षिणं समर्पयामि। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देवी शरणागतवत्सले। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात्कारुण्यभावेन रक्ष रक्ष जनार्दन। नमस्त्रैलोक्यजननि नमस्ते विष्णुवल्लभे त्राहि मां भक्तवरदे वरलक्ष्मी नमोस्तुते। श्रीवरलक्ष्मी देवतायै नमस्कारान् समर्पयामि। नवसूत्र तोरग्रंथि पूजा తోరపుముళ్లను పూజించుట। ఈ తోరమునకు 9 ముడులుండవలెను। ఒక్కొక్క ముడియు తెలియనట్లు విడిగా నుంచి ఒక్కొక్క ముడిని పూజింపవలెను గాని కుప్పగా పెట్టగూడదు। కమలాయై నమః ప్రథమ గ్రంథిం పూజయామి। రమాయై నమః ద్వితీయ గ్రంథిం పూజయామి। లోకమాతృయై నమః తృతీయ గ్రంథిం పూజయామి। విశ్వజనన్యై నమః చతుర్థ గ్రంథిం పూజయామి। మహాలక్ష్మ్యై నమః పంచమ గ్రంథిం పూజయామి। क्षीराब्धितनयायै नमः षष्ठ ग्रंथिं पूजयामि। विश्वसाक्षिण्यै नमः सप्तम ग्रंथिं पूजयामि। चंदसोदर्यै नमः अष्टम ग्रंथिं पूजयामि। हरिवल्लभायै नमः नवम ग्रंथिं पूजयामि। ఈ క్రింది శ్లోకము చదువుచు తోరము కట్టుకునవలెను। బధ్నామి దక్షిణే హస్తే నవసూత్రం శుభప్రదం పుత్రపౌత్రాభివృద్ధిం చ సౌభాగ్యం దేహి మే రమే। వాయనమిచ్చు దానము ఏవం సంపూజ్య కళ్యాణీం వరలక్ష్మీం స్వశక్తితః दातव्यं द्वादशापूपं वायनं हि द्विजातये। इंदिरा प्रतिगृह्णातु इंदिरा वै ददाति च। इंदिरा तारकोभाभ्याम् इंदिरायै नमो नमः।